त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमವ್ಯಯಂ. ತ್ರಿಗುಣದ ವಿಕಾರಗಳಿಗೆ ಗುರಿಯಾಗಿ ಭ್ರಮೆಗೊಳಗಾಗಿರುವ ಜನರು ಪ್ರಕೃತಿಗಿಂತ ವಿಲಕ್ಷಣವಾದ ನನ್ನ ಅವ್ಯಯ ಸ್ವರೂಪವನ್ನು ಅರಿಯರು. Deluded by these threefold dispositions, that is the gunas of Prakriti, this world, that is the embodied souls, does not know me, who am above them and immutable. त्रिभिर्गुणमयैर्भावैः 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 येभिः सर्वमिदं जगत् येभिः सर्वमिदं जगत् येभिः सर्वमिदं जगत् त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मोहितं नाभिजानाति मोहितं नाभिजानाति मामेभ्यः परमव्ययं मामेभ्यः परमव्ययं मामेभ्यः परमव्ययं. मोहितं नाभिजानाति मामेभ्यः परमव्ययं मोहितं नाभिजानाति मामेभ्यः परमव्ययं मोहितं नाभिजानाति मामेभ्यः परमव्ययं. त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययं. त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययं. त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययಂ. ಧನ್ಯವಾದ. ನಮಸ್ಕಾರ. ಶುಭವಾಗಲಿ.